हरि ओं सर्वेभ्यो नमः। प्रश्नोत्तरविधिना लघुसिद्धान्तकौमुद्याः अध्ययनं कुर्मः। वृद्धिसंज्ञासूत्रं किं? वृद्धिरादैच् आद्गुणः इको गुणवृद्धि वृद्धिरेचि। वृद्धिरादैच् आदैच्च वृद्धिसंज्ञा स्यात् इति सूत्रवृत्तिः। वृद्धिरादैच् सूत्रे कति पदानि सन्ति? 5, 3, 2, 1। द्वे पदे स्तः। वृद्धिः प्रथमान्तं पदम्, आदैच् प्रथमान्तं पदम्। द्विपदमिदं सूत्रम्। आदैच् अत्र कः समासः? द्विगुः, द्वन्द्वः, बहुव्रीहिः, तत्पुरुषः। द्वन्द्वः आत् च ऐच् च इति आदैच्। वृद्धिविधायकं सूत्रं किम्? वृद्धिविधायकं सूत्रं किम्? वृद्धिरादैच् आद्गुणः इको गुणवृद्धि वृद्धिरेचि। वृद्धिरेचि इति वृद्धिविधायकं सूत्रमस्ति। सूत्रवृत्तिः आत् एचि परे वृद्धिरेकादेशः स्यात्। उदाहरणानि पश्यामः। कृष्णैकत्वं, गङ्गौखः, देवैश्वर्यं, कृष्णौत्कण्ठ्यम्। वृद्धिरेचि सूत्रे कति पदानि सन्ति? 5, 3, 2, 1। द्वे पदे स्तः। वृद्धिः प्रथमान्तं पदम्, एचि सप्तम्यन्तं पदम्। द्विपदमिदं सूत्रम्। वृद्धिरेचि इति कस्य सूत्रस्य अपवादः? आद्गुणः, अदैङ्गुणः, वृद्धिरादैच्, इको गुणवृद्धि। आद्गुणः इति सूत्रस्य अपवादः, गुणापवादः वृद्धिः। उप एति उपैति अत्र केन सूत्रेण वृद्धिरेकादेशः? आद्गुणः, वृद्धिरेचि, वृद्धिरादैच् एतेधत्यूट्सु। एतेधत्यूट्सु इति सूत्रेण उपैति अत्र वृद्धिरेकादेशः। एतेधत्यूट्सु इति कीदृशं सूत्रम्? संज्ञा, परिभाषा, विधिः, अतिदेशः। विधिसूत्रम्। वृद्धिरेकादेशस्य विधानं क्रियते। एतेधत्यूट्सु सूत्रे कति पदानि सन्ति? 1, 2, 3, 4। एकम्। एतेधत्यूट्सु सप्तम्यन्तं पदम्, एकपदमिदं सूत्रम्। एतेधत्यूट्सु अस्मिन् पदे कः समासः? द्विगुः, द्वन्द्वः, बहुव्रीहिः, तत्पुरुषः। द्वन्द्वः समासविग्रहं कुर्मः। एतिः च, एधतिः च, ऊठ् च इति एत्येधत्यूठः। तेषु एत्येधत्यूट्सु।
विशेषः कः अत्र एतिः एधतिः अत्र इक्ष्तिपोः धात्निर्देशे इति वार्तिकेन ष्टिप्रत्ययः अतः एतिः इति एधतिः इति रूपम् अन्यथा एधधातुः तु आत्मनेपदी वर्तते अतः एधते इति रूपं स्यात् एतेधत्यूट्सु इत्यस्य उदाहरणं नास्ति उपैति उपैधते पृष्ठौहः देवेनैव देवेनैव देवेन एव वृद्धिरेचि इति सूत्रस्य उदाहरणम् अक्ष ऊहिणी इत्यत्र पूर्वपरयोः स्थाने कः आदेशः स्यात् गुणः यण वृद्धिः अयादेशः वृद्धिरेकादेशः स्यात् अक्षादूहिन्यामुपसंख्यानमिति वार्तिकेन अक्ष इति शब्दात् ऊहिणी शब्दे परे वृद्धिरेकादेशः भवति इति वार्तिकार्थः प्रऊढः इत्यत्र पूर्वपरयोः स्थाने कः आदेशः स्यात् गुणः यण वृद्धिः अय वृद्धिः प्रादुहोढोढ्ये शैष्येषु इति वार्तिकेन प्रादुहोढोढ्ये शैष्येषु इति वार्तिके कति पदानि सन्ति एकं द्वे त्रीणि चत्वारि द्वे प्रात् पञ्चम्यन्तं पदम् ऊहोढोढ्ये शैष्येषु सप्तम्यन्तं पदं द्विपदमिदं वार्तिकम् ऊहोढोढ्ये शैष्येषु अस्मिन् पदे कः समासः द्विगुः द्वन्द्वः बहुव्रीहिः तत्पुरुषः द्वन्द्वः विग्रहं पश्यामः ऊहः च ऊढः च ऊढिः च एषः च एष्यः च इति ऊहोढोढ्ये शैषाः तेषु ऊहोढोढ्ये शैष्येषु सुखरितः इत्यत्र पूर्वपरयोः स्थाने कः आदेशः स्यात् गुणः यण वृद्धिः अय वृद्धिरेकादेशः आर् इति वृद्धिः भवति सुखार्थः ऋते च तृतीया समासे इति वार्तिके ऋते च तृतीया समासे इति वार्तिके कति पदानि सन्ति एकं द्वे त्रीणि चत्वारि त्रीणि ऋते सप्तम्यन्तं च अव्ययपदं तृतीया समासे सप्तम्यन्तं त्रिपदमिदं वार्तिकम् तृतीया समासे इत्यत्र कीदृशी सप्तमी औपश्लेषिक सप्तमी अभिव्यापक सप्तमी विषय सप्तमी निर्देश सप्तमी विषय सप्तमी तृतीया समास इत्यस्य अर्थः भवति तृतीया समास विषये तृतीया समासस्य विषये इत्यर्थः कंबल ऋणम् इत्यत्र पूर्वपरयोः स्थाने कः आदेशः स्यात् गुणः यण वृद्धिः अय वृद्धिः कंबलार्णम् इति रूपम् प्रवत्सतरकम्बलवसनार्णदशानां ऋणे इति वार्तिकेन
प्रवत्सतरकम्बलवसनार्णदशानां ऋणेति वार्तिके कति पदानि सन्ति? एकं द्वे त्रीणि चत्वारि। अस्मिन् वार्तिके द्वे पदे स्तः। प्रवत्सतरकम्बलवसनार्णदशानां षष्ठ्यन्तं पदं, ऋणे सप्तम्यन्तं पदं, द्विपदमिदं वार्तिकम्। प्रवत्सतरकम्बलवसनार्णदशानाम् अस्मिन् पदे कः समासः? द्विगुः द्वन्द्वः बहुव्रीहिः तत्पुरुषः। द्वन्द्वः विग्रहं पश्यामः। प्र च वत्सतरः च कम्बलं च वसनं च ऋणं च दश च इति प्रवत्सतरकम्बलदशार्णदशाः। प्रवत्सतरकम्बलवसनार्णदशाः तेषां प्रवत्सतरकम्बलवसनार्णदशानाम् उपसर्गसंज्ञासूत्रं किम्? वृद्धिरादैच् अदेङ्गुणः उपसर्गादृतिधातौ उपसर्गाः क्रियायोगे। उपसर्गाः क्रियायोगे प्रादयः क्रियायोगे उपसर्गसंज्ञाः स्युः। उपसर्गाः क्रियायोगे इति सूत्रे कति पदानि सन्ति? एकं द्वे त्रीणि चत्वारि। द्वे उपसर्गाः प्रथमान्तं क्रियायोगे सप्तम्यन्तं द्विपदमिदं सूत्रम्। प्रादयः उपसर्गाः कति? एकादश, विंशतिः, द्वाविंशतिः, द्वात्रिंशत्, द्वाविंशतिः। प्रपरा अप सम अनु अव निस निर तुस दुर वि आंग नि अधि अपि अति सु उत अभि प्रति परि उप एते प्रादयः। प्रादीनाम् उपसर्गसंज्ञा भवति क्रियया योगे। क्रियायोगे अस्मिन् पदे कः समासः? द्विगुः द्वन्द्वः बहुव्रीहिः तत्पुरुषः। तत्पुरुषः क्रियया योगः इति क्रियायोगः। तस्मिन् क्रियायोगे तृतीया तत्पुरुषः। केचन अत्र षष्ठी तत्पुरुषमपि वदन्ति। क्रियायाः योगः इति क्रियायोगः। धातुसंज्ञासूत्रं किम्? सार्वधातुकार्धधातुकयोः अर्थवदधातुरप्रत्ययः प्रातिपदिकम् उपसर्गाधृतिधातौ भूवादयो धातवः। भूवादयो धातवः। क्रियावाचिनः भ्वादयो धातुसंज्ञाः स्युः इति सूत्रार्थः। भूवादयो धातवः इति सूत्रे कति पदानि सन्ति? एकं द्वे त्रीणि चत्वारि। द्वे पदे स्तः। भूवादयो प्रथमान्तं धातवः प्रथमान्तं द्विपदमिदं सूत्रम्। भूवादयः अस्मिन् पदे कः समासः? द्विगुगर्भकबहुव्रीहिः द्वन्द्वगर्भकतत्पुरुषः कर्मधारयगर्भकबहुव्रीहिः द्वन्द्वगर्भकबहुव्रीहिः। भूवादयः अत्र कः समासः? द्वन्द्वगर्भकबहुव्रीहिः। कथं पश्यामः? भूः च वाह च इति भूवौ अत्र यावत् द्वन्द्वसमासः। अधुना पुनः समासः। भूवौ आदि येषां ते इति भूवादयः बहुव्रीहिः। अतः
द्वन्द्वगर्भक बहुव्रीहिः। प्रऋच्छति प्रार्थति इत्यत्र पूर्वपरयोः स्थाने आर् इति वृद्धिः केन सूत्रेण क्रियते? आर् इति वृद्धिविधायकं सूत्रं किमस्ति? वृद्धिरेचि उपसर्गादृति धातौ इको गुणवृद्धि एतेधत्यूट्सु उपसर्गादृति धातौ। उपसर्गादृति धातौ इति सूत्रे कति पदानि सन्ति? 1 2 3 4 त्रीणि त्रिपदमिदं सूत्रम्। उपसर्गात् पञ्चम्यन्तं ऋति सप्तम्यन्तं धातौ सप्तम्यन्तं त्रिपदमिदं सूत्रम्। प्रएजते प्रेजते इत्यत्र पूर्वपरयोः स्थाने कः आदेशः? वृद्धिः, गुणः, पूर्वरूपं, पररूपम्। पररूपम् एङ्गि पररूपम् इति सूत्रेण पररूपमेकादेशः भवति। एङ्गि पररूपम् इति सूत्रे कति पदानि सन्ति? 1 2 3 4 द्वे पदे स्तः। एङ्गि सप्तम्यन्तं पररूपं प्रथमान्तं द्विपदमिदं सूत्रम्। वृत्तिस्तु आद् उपसर्गात् एङ्गादौ धातौ परे पररूपमेकादेशः स्यात्। टी संज्ञा सूत्रं किम्? टितात्मने पदानां टेरे अदेङ्गुणः वृद्धिरादैच् अचोन्त्यादि टी। टी संज्ञा सूत्रमस्ति अचोन्त्यादि टी। अचोन्त्यादि टी इति सूत्रे कति पदानि सन्ति? 1 2 3 4 त्रीणि। अचः षष्ठ्यन्तम् अन्त्यादि प्रथमान्तं टी प्रथमान्तं त्रिपदमिदं सूत्रम्। अन्त्यादि अस्मिन् पदे कः समासः? द्विगुः, द्वन्द्वः, कर्मधारयः, बहुव्रीहिः। बहुव्रीहिः कथम्? अन्त्यः आदिः यस्य तत् इति अन्त्यादि बहुव्रीहिः। अन्त्यः कः? अन्ते भवः अन्त्यः। राजन् इत्यत्र टी संज्ञकं किमस्ति? रा, ज, अ, अन्। अन् इति टी संज्ञकं शब्दस्वरूपं वर्तते। शक इत्यत्र टी संज्ञकं किमस्ति? शकारोत्तरवर्ती अकारः, ककारोत्तरवर्ती अकारः, शवर्णः, कवर्णः। शक इत्यत्र टी संज्ञकं किमस्ति? ककारोत्तरवर्ती अकारः, अन्त्यः अकारः टी संज्ञकवर्णः वर्तते। शक अन्धुः, मनस् ईशा, मृत अण्डः एतेषु स्थलेषु पूर्वपरयोः स्थाने कः आदेशः भवति? गुणैकादेशः, वृद्धिरेकादेशः, पूर्वरूपमेकादेशः, पररूपमेकादेशः। पररूपमेकादेशः शकन्ध्वादिषु पररूपं वाच्यमिति वार्तिकेन। तच्च टेः स्थाने पररूपं भवति। यथा मनस् अत्र अस् इति गच्छति, पररूपम् इ इति आदेशः भवति। मनीषा इति रूपं सिद्ध्यति। शकन्ध्वादिषु पररूपं वाच्यमिति वार्तिके कति पदानि सन्ति?
एकम द्वे त्रीणि चत्वारि त्रीणि पदानि सन्ति। शकन्ध्वादिषु सप्तम्यन्तं पदं पररूपं प्रथमान्तं वाच्यं प्रथमान्तं त्रिपदमिदं वार्तिकम्। शिवायो नमः शिव एहि अत्र पूर्वपरयोः स्थाने पररूपमेकादेशः केन सूत्रेण क्रियते? एङि पररूपं शकन्ध्वादिषु पररूपं वाच्यम् ओमाङ्गोश्च देवे पररूपम्। ओमाङ्गोश्च ओमाङ्गोश्च इति सूत्रे कति पदानि सन्ति? एकं द्वे त्रीणि चत्वारि। द्वे पदे स्तः। ओमाङ्गोः सप्तम्यन्तं च अव्ययपदं द्विपदमिदं सूत्रम्। ओम च आंग चिति ओमांगौ द्वन्द्व समासः तयोः ओमांगोः। असिद्धं रिक्तस्थानम् अन्तरङ्गे। असिद्धं बहिरङ्गम् अन्तरङ्गे, असिद्धम् अन्तरङ्गम् अन्तरङ्गे, असिद्धं पूर्वत्र अन्तरङ्गे, असिद्धं भवति अन्तरङ्गे, असिद्धं बहिरङ्गम् अन्तरङ्गे। रिक्तस्थानं कार्यम् अन्तरङ्गम्। गृहस्य कार्यम् अन्तरङ्गम्, गुणसन्धेः कार्यम् अन्तरङ्गम्, सर्वकारस्य कार्यम् अन्तरङ्गम्, धातूपसर्गयोः कार्यम् अन्तरङ्गम्। धातूपसर्गयोः कार्यम् अन्तरङ्गम्, अन्यत् कार्यं बहिरङ्गम्। बहिरङ्गं कार्यम् अन्तरङ्गे कार्ये प्राप्ते असिद्धं भवति। अधोलिखितेषु अतिदेशसूत्रं किम्? आद्गुणः वृद्धिरेचि अन्तादिवच्च स्थानेऽन्तरतमः। अन्तादिवच्च इति अतिदेशसूत्रम्। अन्तादिवच्च इति सूत्रे कति पदानि सन्ति? एकं द्वे त्रीणि चत्वारि। द्वे पदे स्तः। अन्तादिवत् अव्ययपदं च अव्ययपदं द्विपदमिदं सूत्रम्। अन्तादि अस्मिन् पदे कः समासः? द्विगुः, द्वन्द्वः, कर्मधारयः, बहुव्रीहिः। द्वन्द्वः। अन्तश्च आदिश्च इति अन्तादि द्वन्द्वसमासः। अन्तादिभ्यां तुल्यम् अन्तादिवत्। अत्र समासः नास्ति, तुल्यार्थे वत् इति तद्धितप्रत्ययः वर्तते। तद्धितप्रकरणे वत् प्रत्ययः उतः अस्ति, अतः अन्तादिवत्। दैत्य अरिहि अत्र पूर्वपरयोः स्थाने कः आदेशः? यणादेशः, गुणादेशः, दीर्घादेशः, वृद्धिरेकादेशः। दीर्घः। अकः सवर्णे दीर्घः इति सूत्रम्। अकः सवर्णे दीर्घः इति सूत्रे कति पदानि सन्ति? एकं द्वे त्रीणि चत्वारि। त्रीणि। अकः षष्ठ्यन्तं सवर्णे सप्तम्यन्तं दीर्घः प्रथमान्तं त्रिपदमिदं सूत्रम्। हरे अव हरेव अत्र पूर्वपरयोः स्थाने कः आदेशः?
पूर्वरूपं गुणः दीर्घः पररूपम् पूर्वरूपम् एकादेशः एङ्गः पदान्तादति इति सूत्रेण एङ्गः पदान्तादति इति सूत्रे कति पदानि सन्ति? 1 2 3 4 त्रीणि एङ्गः पञ्चम्यन्तं पदं पदान्तात् पञ्चम्यन्तम् अति सप्तम्यन्तं त्रिपदमिदं सूत्रम् एङ्गः पदान्तादति इति कीदृशं सूत्रम्? संज्ञा परिभाषा विधिः अतिदेशः विधिः पूर्वरूप विधानं क्रियते अतः विधानं क्रियते विधिः अधोलिखितेषु कस्य शब्दस्य अर्थः विकल्पविधिः भवति? विभाषापदस्य वा पदस्य शाकल्यस्य इति पदस्य सर्वेषां पदानाम् अर्थः विकल्पविधिः भवति। कस्य? सर्वेषां। यदि सूत्रे एतानि पदानि आगच्छन्ति चेत् तर्हि तत्कार्यं वैकल्पिकं भवति। गो अग्रम अत्र कः सन्धिः? पूर्वरूपसन्धिः, गुणसन्धिः, दीर्घसन्धिः, प्रकृतिभावसन्धिः। प्रकृतिभावसन्धिः। सूत्रमस्ति सर्वत्र विभाषा गोः। सर्वत्र विभाषा गोः इति सूत्रे कति पदानि सन्ति? 1 2 3 4 त्रीणि। सर्वत्र अव्ययपदं विभाषा प्रथमान्तं गोः षष्ट्यन्तं त्रिपदमिदं सूत्रम्। परिभाषा सूत्रमस्ति आद्गुणः अन्तादिवच्च अकसवर्णे दीर्घः अनेकाल्शित सर्वस्य। आद्गुणः गुणसंज्ञासूत्रम्, अन्तादिवच्च अतिदेशसूत्रम्, अकसवर्णे दीर्घादेश विधिसूत्रमस्ति, अनेकाल्शित सर्वस्य परिभाषा सूत्रमस्ति। अनेकाल्शित सर्वस्य। अनेकाल्शित सर्वस्य इति सूत्रे कति पदानि सन्ति? 1 2 3 4 त्रीणि। अनेकाल प्रथमान्तं षित् प्रथमान्तं सर्वस्य षष्ठ्यन्तं त्रिपदमिदं सूत्रम्। अनेकाल अस्मिन् पदे कः समासः? तत्पुरुषगर्भकद्विगुः, तत्पुरुषगर्भकद्वन्द्वः, कर्मधारयः, तत्पुरुषगर्भकबहुव्रीहिः। तत्पुरुषगर्भकबहुव्रीहिः। समास विग्रहं पश्यामः। न एकः अनेकः इति नय तत्पुरुषः। अनेकः अल यस्मिन् इति अनेकाल बहुव्रीहिः। षित् अस्मिन् पदे कः समासः? द्विगुः, द्वन्द्वः, कर्मधारयः, बहुव्रीहिः। बहुव्रीहिः। ष इत यस्य इति षित्
बहुव्रीहिः। ङित् आदेशः समग्रस्य स्थानिनः स्थाने न भवति इति कस्य सूत्रस्य अर्थः? अनेकाल्शित् सर्वस्य ङिच्च अत आदेः अलोन्त्यस्य ङिच्च इति सूत्रं वदति। ङित् अनेकालपि ङित् आदेशः समग्रस्य स्थानिनः स्थाने न भवति, अन्त्यस्य अलः स्थाने भवति। ङिच्च इति सूत्रे कति पदानि सन्ति? एकं, द्वे, त्रीणि, चत्वारि। द्वे पदे स्तः। ङित् प्रथमान्तं च अव्ययपदं द्विपदमिदं सूत्रम्। ङित् अस्मिन् पदे कः समासः? द्विगुः, द्वन्द्वः, कर्मधारयः, बहुव्रीहिः। बहुव्रीहिः ङ इत् यस्य इति ङित् बहुव्रीहिः। गो अग्रम गवाग्रम अत्र ओकारस्य स्थाने अवङ् आदेशः केन सूत्रेण विधीयते? ङिच्च अनेकालशित् सर्वस्य अवङ् स्फोटायनस्य इङः पदान्तादति। अवङ् स्फोटायनस्य स्फोटायन महर्षेः मते गो अग्रम अत्र ओकारस्य स्थाने अवङ् आदेशः भवतु, अतः वैकल्पिकः अयं विधिः। अवङ् स्फोटायनस्य इति सूत्रे कति पदानि सन्ति? एकं, द्वे, त्रीणि, चत्वारि। द्वे पदे स्तः। अवङ् प्रथमान्तं स्फोटायनस्य षष्ठ्यन्तं द्विपदमिदं सूत्रम्। अवङ् स्फोटायनस्य इति कीदृशः विधिः? नित्यः, विकल्पः, अविधिः, न कोऽपि। विकल्पः, विकल्पेन कार्यं क्रियते। गो इन्द्रः गवेन्द्रः अत्र ओकारस्य स्थाने अवङ् आदेशः केन सूत्रेण विधीयते? इन्द्रे च अनेकाल्शित् सर्वस्य अवङ् स्फोटायनस्य इङः पदान्तादति। इन्द्रे च इन्द्रे च इति सूत्रे कति पदानि सन्ति? एकं, द्वे, त्रीणि, चत्वारि। द्वे। इन्द्रे सप्तम्यन्तं च अव्ययम् द्विपदमिदं सूत्रम्। इन्द्रे च इति कीदृशः विधिः? नित्यः, विकल्पः, अविधिः, न कोऽपि। अयं विधिः नित्यः। आरम्भसामर्थ्यान् नित्यमिदं तत्त्वबोधिनी टीकायां वैयाकरणसिद्धान्तकौमुद्याः एषा टीका वर्तते। दूरात् धूते च इति कीदृशं सूत्रम्? संज्ञा, परिभाषा, विधिः, अधिकारः। संज्ञा विकल्पेन प्लुतसंज्ञां करोति एतत् सूत्रम्। दूरात् धूते च इति सूत्रे कति पदानि सन्ति? एकं, द्वे, त्रीणि, चत्वारि। त्रीणि। दूरात् पञ्चम्यन्तं, हूते सप्तम्यन्तं च अव्ययम् त्रिपदमिदं सूत्रम्। प्लुतात् तथा प्रगृह्यात् अचिपरे नित्यं प्रकृतिभावः स्यात् इति कस्य सूत्रस्य अर्थः? प्लुतसंज्ञकात् तथा प्रगृह्यसंज्ञकात् यदि अच परे भवति तर्हि नित्यं प्रकृतिभावः स्यात्, कस्य सूत्रस्य अर्थः? इन्द्रे च प्लुतप्रगृह्या अचि नित्यम् अवङ् स्फोटायनस्य इङः पदान्तादति। प्लुतप्रगृह्या अचि नित्यम् इति सूत्रम्
प्रकृतिभावं करोति। लुत प्रक्रिया च नित्यम् इति सूत्रे कति पदानि सन्ति? एकं, द्वे, त्रीणि, चत्वारि। त्रीणि। लुत प्रक्रिया प्रथमान्तम् अचि सप्तम्यन्तम् नित्यम् अव्ययम् त्रिपदमिदं सूत्रम्। उदाहरणमस्ति अस्य सूत्रस्य आगच्छ कृष्ण अत्र गौश्चरति। कृष्ण इति णकारोत्तरवर्ती अकारस्य प्लुतसंज्ञा क्रियते। तेन सूत्रेण पृष्ठे आसीत् दूरात् धूते च इति सूत्रेण प्लुतसंज्ञा क्रियते। पुनः प्रकृतिभाव विधिः प्रकृतिभावादेशः केन सूत्रेण क्रियते? लुत प्रक्रिया च नित्यम्। आगच्छ कृष्ण अत्र गौश्चरति। कृष्ण अत्र एतस्मिन् वाक्ये दूरात् संबोधनं क्रियते, अतः प्लुतसंज्ञा। प्लुतसंज्ञायाः अग्रे अचि वर्तते, अकारः वर्तते, अतः प्रकृतिभावसन्धिः। लुत प्रक्रिया च नित्यम् इत्यनेन सन्धिः। प्रगृह्यसंज्ञा सूत्रं किम्? ईदूदे द्विवचनं प्रगृह्यम्। लुत प्रगृह्या अचि नित्यम् अवङ्स्फोटायनस्य हिङ्गः पदान्तादति। एतेषु प्रगृह्यसंज्ञा सूत्रम्। वस्तुतः अत्र लघुसिद्धान्तकौमुद्यां पञ्चसूत्राणि प्रगृह्यसंज्ञां कुर्वन्ति। एतेषु किं सूत्रमस्ति? ईदूदे द्विवचनं प्रगृह्यम्। ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रे कति पदानि सन्ति? एकं, द्वे, त्रीणि, चत्वारि। त्रीणि पदानि सन्ति। ईदूदेद् प्रथमान्तं, द्विवचनं प्रथमान्तं, प्रगृह्यं प्रथमान्तं, त्रिपदमिदं सूत्रम्। ईकारान्तं द्विवचनं यथा हरिः हरी हरयः, अत्र द्विवचनं हरी। ऊकारान्तं द्विवचनं विष्णु, एकारान्तं द्विवचनं लते। एतेषां पदानां प्रगृह्यसंज्ञा भवति। तेन सूत्रेण ईदूदे द्विवचनं प्रगृह्यम्। प्रगृह्यसंज्ञायाः फलं किमस्ति? प्रकृतिभावः। केन सूत्रेण? प्लुत प्रक्रिया अचि नित्यम् इति सूत्रेण प्रकृतिभावसन्धिः। ईदूदेत् अस्मिन् पदे कः समासः? द्विगुः, द्वन्द्वः, कर्मधारयः, बहुव्रीहिः। द्वन्द्वः। विग्रहं पश्यामः। ईत् च, ऊत् च, एत् च इति ईदूदेत् द्वन्द्वः। हरि एतौ अत्र प्रकृतिभावसन्धिः केन सूत्रेण विधीयते? प्रक्रिया च नित्यम् अनेकाल्शित् सर्वस्य ईदूदे द्विवचनं प्रगृह्यम् हिङ्गः पदान्तादति। प्रकृतिभावसन्धि विधायकं सूत्रं तु लुत प्रक्रिया च नित्यम् इति वर्तते। प्रगृह्यसंज्ञासूत्राणि भिन्नानि सन्ति, परन्तु प्रकृतिभावसन्धिसूत्रं प्लुते प्रगृह्ये च लुत प्रक्रिया च नित्यं वर्तते। ईदूदे द्विवचनं प्रगृह्यम् इत्यनेन तु प्रगृह्यसंज्ञा। अमी ईशाः अत्र प्रकृतिभावसन्धिः केन सूत्रेण विधीयते? लुत प्रक्रिया च नित्यम् अनेकालशित् सर्वस्य ईदूदे द्विवचनं प्रगृह्यम् हिङ्गः पदान्तादति। लुत प्रक्रिया च नित्यम् इति सूत्रेण एव प्रकृतिभावसन्धिः। अदसो मात् इत्यनेन तु प्रगृह्यसंज्ञा। प्रगृह्यसंज्ञा सूत्रमस्ति अत्र अदसो मात्। अदसो मात् इति सूत्रे कति पदानि सन्ति? एकं, द्वे, त्रीणि, चत्वारि। द्वे पदे स्तः। अदसः षष्ठ्यन्तं, मात् पञ्चम्यन्तं, द्विपदमिदं सूत्रम्।
ईदूतौ प्रगृह्यौ इति अनुवृत्तिः। अदः शब्दस्य रूपाणि कथम्? असौ अमु अमी प्रथमायां विभक्तौ। अतः उदाहरणानि भवन्ति अमु आसाते। अत्र ऊकारस्य प्रगृह्यसंज्ञा भवति। अमी ईशा ईकारस्य प्रगृह्यसंज्ञा भवति। चादिगणे पठितानां शब्दानां निपातसंज्ञा केन सूत्रेण क्रियते? उपसर्गाः क्रियायोगे चादयो सत्त्वे ईदुदे द्विवचनं प्रगृह्यं भूवादयो धातवः। निपातसंज्ञा सूत्रमस्ति एतत्, परन्तु चादिगणे पठितानां शब्दानामेव निपातसंज्ञां करोति। चादयो सत्त्वे, चादिगणः च पशु वट् इत्यादि शब्दाः तत्र पठिताः वर्तन्ते। चादयो सत्त्वेति सूत्रे कति पदानि सन्ति? 1 2 3 4 द्वे पदे स्तः। चादयः प्रथमान्तम्, असत्त्वे सप्तम्यन्तं द्विपदमिदं सूत्रम्। च आदौ येषां ते चादयः, अत्र बहुव्रीहि समासः। न सत्त्वे असत्त्वे न तत्पुरुषः। असत्त्वे अर्थात् अद्रव्ये, द्रव्य भिन्ने अर्थे। सत्त्वं नाम द्रव्यम् अर्थात् पदार्थः, द्रव्यं पदार्थः। असत्त्वे अपदार्थे। प्रादिगणे पठितानां शब्दानां प्र आदि निपात केन सूत्रेण क्रियते? प्रादिगणे पठितानां शब्दानां निपातसंज्ञा केन सूत्रेण क्रियते? उपसर्गाः क्रियायोगे चादयो सत्त्वे प्रादयः भूवादयो धातवः। उपसर्गाः क्रियायोगे इति तु उपसर्गसंज्ञासूत्रं वर्तते। चादयो सत्त्वे इति निपातसंज्ञासूत्रं, परन्तु चादिगणे पठितानां शब्दानां निपातसंज्ञां करोति। भूवादयो धातवः धातुसंज्ञासूत्रं। प्रादयः प्रादिगणपठितशब्दानां निपातसंज्ञां करोति। प्रादयः साधु उत्तरमस्ति। प्रादयः इति सूत्रे कति पदानि सन्ति? 1 2 3 4 एकं। प्रादयः प्रथमान्तं पदम्, एकपदमिदं सूत्रम्। अनुवृत्तिः अत्र असत्त्वे निपाताः इति अनुवृत्तिः भवति। प्र आदौ येषां ते प्रादयः इति बहुव्रीहि समासः। निपात एकाजनाङ् इति सूत्रेण का संज्ञा क्रियते? पदसंज्ञा, प्लुतसंज्ञा, निपातसंज्ञा, प्रगृह्यसंज्ञा। प्रगृह्यसंज्ञा क्रियते। निपात एकाजनाङ् सूत्रेण प्रगृह्यसंज्ञा। प्रगृह्यसंज्ञा सूत्रम् एतत् अस्ति। सूत्रवृत्ति वर्तते एको अच् निपातः आङ् वर्जः प्रगृह्य स्यात्। उदाहरणम् इ इन्द्रः उ उमेशः। निपात एकाजनाङ् इति सूत्रे कति पदानि सन्ति? 1 2 3 4 त्रीणि। निपातः प्रथमान्तम्, एकात् प्रथमान्तम्। एकात् अत्र समासः एकः अच् यस्मिन् बहुव्रीहि। अनाङ् प्रथमान्तं पदम्, अत्र समासः न आङ् इति न तत्पुरुषः, त्रिपदमिदं सूत्रम्। अनुवृत्तिः प्रगृह्यः, प्रगृह्यपदस्य अनुवृत्तिः अस्मिन् सूत्रे भवति। आ इति निपातः कुत्र आङ् भिन्नः अर्थात् अङ्घित्। आ इति रूपं द्विधा मिलति। एकं तु आ इति इत्येव निपात वर्तते। द्वितीयः निपातः आङ् इति वर्तते। तत्र ङकारस्य हलन्त्यम् इत्यनेन इत्संज्ञायां तस्य लोपः लोपे कृते आ इति शिष्यते। अतः आ इति रूपद्वयं वर्तते, परन्तु एकत्र ङित् वर्तते, अर्थात् ङकारस्य संज्ञा आङ् मध्ये, एकत्र अङ्गित् वर्तते यत्र ङित् नास्ति। वाक्ये स्मरणे च अल्पार्थे कथं वयम् आ इति रूपं दृष्ट्वा वक्तुं शक्नुमः? एतत् रूपम् अङ्गित् वर्तते। अत्र आङ्
भिन्नं रूपं वर्तते। आ इति निपातः कुत्र आङ् भिन्नः। वाक्ये स्मरणे च अङ्गित् भवति, आङ् भिन्नः शब्दः भवति, आङ् भिन्नं रूपं भवति। अन्यत्र सर्वत्र आङ् इत्यस्यैव आ रूपं शेषं भवति। पंक्ति वर्तते वाक्यस्मरणयोर् अङ्गित्। अहो ईशाः इत्यत्र प्रगृह्यसंज्ञा केन सूत्रेण क्रियते। निपात एका जनाङ् चादयो सत्त्वे ईदूदे द्विवचनं प्रगृह्यम् ओत्। ओत् इति सूत्रेण क्रियते। अहो इत्यत्र ओकारस्य प्रगृह्यसंज्ञा भवति। ओदन्तो निपातः प्रगृह्यस् इति सूत्रवृत्तिः। अहो इति निपातः वर्तते, पुनः ओकारान्तः निपातः वर्तते। अतः तस्य अहो इत्यस्य प्रगृह्यसंज्ञा, प्रगृह्यसंज्ञायां तु प्लुतप्रगृह्याचि नित्यं नित्यमेन प्रकृतिभावसन्धिः। ओत् इति सूत्रे कति पदानि सन्ति? 1 2 3 4 एकमेव पदमस्ति अत्र। ओत् प्रथमान्तं पदम्, एकपदमिदं सूत्रम्। अधो लिखितेषु प्रगृह्यसंज्ञासूत्रं किमस्ति? आद्गुणः सम्बुद्धौ शाकलस्येतावनार्षे उपसर्गाः क्रियायोगे प्रादयः। अत्र सम्बुद्धौ शाकलस्येतावनार्षे इति प्रगृह्यसंज्ञासूत्रं वर्तते। आद्गुणः गुणविधायकं सूत्रं वर्तते। उपसर्गाः क्रियायोगे उपसर्गसंज्ञासूत्रं वर्तते। प्रादयः प्रादिगणपठितशब्दानां निपातसंज्ञां करोति। सम्बुद्धौ शाकल्यस्येतावनार्षे इति प्रगृह्यसंज्ञासूत्रमस्ति। सम्बुद्धौ शाकल्यस्येतावनार्षे इति सूत्रे कति पदानि सन्ति? 1 2 3 4 चत्वारि। सम्बुद्धौ सप्तम्यन्तं, शाकल्यस्य षष्ठ्यन्तं, इतौ सप्तम्यन्तं, अनार्षे सप्तम्यन्तम्। अनार्षे इत्यत्र कः समासः? न आर्षे इति अनार्षे नय समासः। आर्षं किं भवति? वैदिकम्। अनार्षे अवैदिके, वैदिक भिन्ने चतुष्पदमिदं सूत्रम्। अनुवृत्तिः अत्र ओत् प्रगृह्यम्। उदाहरणं वर्तते विष्णो इति शब्दे परे प्रगृह्यसंज्ञा भवति। विष्णो ओकारस्य। सम्बुद्धौ इति पदे कीदृशी सप्तमी? विषयसप्तमी, निमित्तसप्तमी, औपश्लेषिकसप्तमी, परसप्तमी। निमित्तसप्तमी, सम्बुद्धिनिमित्तकः ओकारः इति अर्थः। विष्णो इति सम्बोधनपदं भवेत्। किमु उक्तं किम् उक्तम्? अत्र उकारस्य स्थाने वकार आदेशः केन सूत्रेण विद्यते? मय उयो वो वा वान्तो यु प्रत्यये इको यणचि एचोयवायावः। एचोयवायावः एच स्थाने अय अव आय आव आदेशान् करोति। इको यणचि इक स्थाने यणादेशं करोति। वान्तो यु प्रत्यये अय अव आव आदेशौ करोति। अव आव आदेशौ करोति। मय उयो वो वा इति सूत्रेण उकारस्य स्थाने वकारादेशः क्रियते। वा अर्थात विकल्पेन कार्यम् एतद् भवति। मय उयो वो वा इति सूत्रे कति पदानि सन्ति? 1 2 3 4 चत्वारि पदानि सन्ति। मयः पञ्चम्यन्तं पदम्। मय प्रत्याहारः अर्थात मयः अग्रे उयः षष्ठ्यन्तं पदम्। उयः इति निपातस्य शेषः उकारः यः वर्तते तस्य स्थाने
वः आदेशः भवति, वकारादेशः भवति। वः इति प्रथमान्तं पदम्। वा विकल्पेन एतत् कार्यं भवति। अव्ययपदं चतुष्पदमिदं सूत्रम्। अनुवृत्तिः अचि। मय उयो वो वा इति कीदृशः विधिः। नित्यः वैकल्पिकः अनित्यः अविधिः। वैकल्पिकः विधिः। वा इति पदकारणात् वा विभाषा अथवा कस्यचित् नाम अथवा विकल्पेन इति पदानि आगच्छन्ति चेत् वैकल्पिकः विधिः। चक्री अत्र चक्री अत्र इति प्रयोगे ईकारस्य स्थाने ह्रस्वादेशः केन सूत्रेण विधीयते। मय उयो वो वा वान्तो इ प्रत्यये इको यणचि इको सवर्णे शाकल्यस्य ह्रस्वश्च। इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रेण चक्री दीर्घ इकारस्य स्थाने ह्रस्व इकारादेशः। इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रे कति पदानि सन्ति? 1 3 5 7 5। इकः षष्ठ्यन्तम् असवर्णे सप्तम्यन्तं शाकल्यस्य षष्ठ्यन्तं ह्रस्वः प्रथमान्तं च अव्ययं पञ्चपदमिदं सूत्रम्। अनुवृत्ति अत्र भवति अचि पदान्तस्य। अचि परे पुनः पदान्तस्य एकस्थाने एतत् कार्यं भवति, ह्रस्वादेशः भवति। वाप्याम् अश्वः सप्तमी तत्पुरुषे समासानन्तरं विभक्तिलोपानन्तरं वापि अश्वः इति अत्र इति दशायाम् ईकारस्य स्थाने ह्रस्वादेशस्य निषेधः केन क्रियते? ह्रस्वादेशः न भवतु इति किं सूत्रं वदति? मय उयो वो वा वान्तो इ प्रत्यये इको यणचि न समासे। न समासे इति वार्तिकेन। गौर्यौ इति प्रयोगे यकारस्य द्वित्वं केन सूत्रेण विधीयते? अनचि च वान्तो इ प्रत्यये इको यणचि अचोरहाभ्यां द्वे। अचोरहाभ्यां द्वे इति सूत्रेण। अचोरहाभ्यां द्वे इति सूत्रे कति पदानि सन्ति? 1 2 1 3 5 7 त्रीणि पदानि सन्ति। अचः पञ्चम्यन्तं रहाभ्यां पञ्चम्यन्तं द्वे प्रथमान्तं पदं त्रिपदमिदं सूत्रम्। अचः परे पुनः रकार हकाराभ्याम् इत्यपि पञ्चम्यन्तम्। रकार हकाराभ्यां परे यकारस्य स्थाने द्वित्वं भवति, द्वित्वादेशः। अनुवृत्तिः यरः वा विकल्पेन। यरः द्वित्वं भवति। यर प्रत्याहारे य वर्णः आगच्छति, अतः गौर्यौ अत्र यकारस्य द्वित्वम्। अचोरहाभ्यां द्वे इति कीदृशः विधिः? नित्यः वैकल्पिकः अनित्यः अविधिः। वैकल्पिकः विधिः, यतोहि वा इति अनुवृत्तिः भवति। ब्रह्मा ऋषिः। ब्रह्म ऋषिः अत्र ह्रस्वादेशः। ब्रह्मा ब्रह्म ह्रस्वादेशः केन सूत्रेण विधीयते? अनचि च प्लुतप्रगृह्या अचि नित्यं ऋत्यकः अचोरहाभ्यां द्वे। ह्रस्वादेशसूत्रं किम्? ऋत्यकः। ऋत्यकः इति सूत्रे कति पदानि सन्ति? 1 2 3 4 द्वे। ऋति पञ्चम्यन्तम् अकः षष्ठ्यन्तं द्विपदमिदं सूत्रम्। अनुवृत्तिः शाकल्यस्य ह्रस्वः पदान्तस्य। पदान्तस्य अकः ह्रस्वादेशः भवति। शाकल्यस्य मते किं परे? ऋति परे, ह्रस्व ऋकारे परे। धन्यवादाः। जयतु संस्कृतम्।
जयतु भारतम्।